चरकसंहिता सूत्रस्थानम् अष्टाविंशोऽध्यायः। विविधाशितपीतीयोऽध्यायः। अथातो विविधाशितपीतीयमध्यायं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। विविधमशितं पीतं लीढं खादितं जन्तोर्हितमन्तरग्निसन्धुक्षितबलेन यथा स्वेनोष्मणा सम्यग्विपच्यमानं कालवदनवस्थित सर्वधातुपाकमनुपहत सर्वधातूष्ममारुतस्रोतः केवलं शरीरमुपचयबलवर्णसुखायुषा योजयति शरीरधातूनूर्जयति च। धातवो हि धात्वाहाराः प्रकृतिमनुवर्तन्ते। तत्राहारप्रसादाख्यो रसः किट्टै च मलाख्यमभिनिर्वर्तते। किट्टात् स्वेदमूत्रपुरीषवातपित्तश्लेष्माणः कर्णाक्षिनासिकास्य लोमकूपप्रजननमलाः केशश्मश्रुलोमनखादयश्चावयवाः पुष्यन्ति तु आहाररसाद्रसरुधिरमांसमेदोऽस्थिमज्ज शुक्रौजांसि पञ्चेन्द्रियद्रव्याणि धातुप्रसादसंज्ञकानि शरीरसन्धिबन्धपिच्छादयश्चावयवाः। ते सर्व एव धातवो मलाख्याः प्रसादाख्याश्च रसमलाभ्यां पुष्यन्तः स्वं मानमनुवर्तन्ते यथा वयः शरीरम्। एवं रसमलौ स्वप्रमाणावस्थितावाशयस्य समधातोर्धातुसाम्यमनुवर्तयतः। निमित्ततस्तु क्षीणवृद्धानां प्रसादाख्यानां धातूनां वृद्धिक्षयाभ्याम् आहारमूलाभ्यां रसः साम्यमुत्पादयति आरोग्याय किट्टै च मलानामेवमेव। स्वमानातिरिक्ताः पुनरुत्सर्गिणः शीतोष्णपर्यायगुणैश्चोपचर्यमाणा मलाः शरीरधातुसाम्यकराः समुपलभ्यन्ते। तेषां तु मलप्रसादाख्यानां धातूनां स्रोतांस्ययनमुखानि तानि यथाविभागेन यथास्वं धातूनापूरयन्ति। एवमिदं शरीरमशितपीतलीढखादितप्रभवम् अशितपीतलीढखादितप्रभवाश्चास्मिन् शरीरे व्याधयो भवन्ति। हिताहितोपयोगविशेषास्त्वत्र शुभाशुभविशेषकरा भवन्ति इति। एवं वादिनं भगवन्तमात्रेयमग्निवेश उवाच। दृश्यन्ते हि भगवन् हितसमाख्यातमपि आहारमुपयुञ्जाना व्याधिमन्तश्च अगदाश्च तथैवाहितसमाख्यातम्। एवं दृष्टे कथं हिताहितोपयोगविशेषात्मकं शुभाशुभविशेषमुपलभामः इति। तमुवाच भगवान् आत्रेयः। न हिताहारोपयोगिनाम् अग्निवेश तन्निमित्ता व्याधयो जायन्ते न च केवलं हिताहारोपयोगादेव सर्वव्याधिभयमतिक्रान्तं भवति। सन्ति हि ऋते अपि अहिताहारोपयोगाद् अन्या रोगप्रकृतयः तद्यथा कालविपर्ययः प्रज्ञापराधः शब्दस्पर्शरूपरसगन्धाश्चासात्म्या इति। ताश्च रोगप्रकृतयो रसान् सम्यगुपयुञ्जानमपि पुरुषम् अशुभेनोपपादयन्ति। तस्माद्हिताहारोपयोगिनोऽपि दृश्यन्ते व्याधिमन्तः। अहिताहारोपयोगिनां पुनः कारणतो न सद्यो दोषवान् भवति अपचारः। न हि सर्वाणि अपथ्यानि तुल्यदोषाणि न च सर्वे दोषास्तुल्यबलाः न च सर्वाणि शरीराणि व्याधिक्षमत्वे समर्थानि भवन्ति। तदेव ह्यपथ्यं देशकालसंयोगवीर्यप्रमाणातियोगाद् भूयस्तरमपथ्यं सम्पद्यते। स एव दोषः संसृष्टयोनिर्विरुद्धोपक्रमो गम्भीरानुगतश्चिरस्थितः प्राणायतनसमुत्थो
मर्मोपघाती कष्टतमः क्षिप्रकारितमश्च सम्पद्यते। शरीराणि च अतिस्थूलानि अतिकृशानि अनिविष्टमांसशोणितास्थीनि दुर्बलानि असात्म्याहारोपचितानि अल्पाहाराणि अल्पसत्त्वानि च भवन्ति अव्याधिसहानि विपरीतानि पुनर्व्याधिसहानि। एभ्यश्चैवापथ्याहारदोषशरीरविशेषेभ्यो व्याधयो मृदवो दारुणाः क्षिप्रसमुत्थाश्चिरकारिणश्च भवन्ति। त एव वातपित्तश्लेष्माणः स्थानविशेषे प्रकुपिता व्याधिविशेषान् अभिनिर्वर्तयन्ति अग्निवेश। तत्र रसादिषु स्थानेषु प्रकुपितानां दोषाणां यस्मिन् स्थाने ये ये व्याधयः सम्भवन्ति तान् यथावदनुव्याख्यास्यामः। अश्रद्धाचारुचिश्चास्य वैरस्यमरसज्ञता हृल्लासो गौरवन्तन्द्रा साङ्गमर्दो ज्वरस्तमः पाण्डुत्वं स्रोतसां रोधः क्लैब्यं साधः कृशाङ्गता नाशोऽग्नेरयथा कालं वलयः पलितानि च रसप्रदोषजा रोगा वक्ष्यन्ते रक्तदोषजाः कुष्ठविसर्पपीडका रक्तपित्तमसृक्तरः गुदमेढ्रास्यपाकश्च प्लीहा गुल्मोऽथ विद्रधिः नीलिका कामलाव्यङ्गः पिप्लवस्तिलकालकाः ददृश्चर्मदलं श्वित्रं पामाकोठास्रमण्डलम् रक्तप्रदोषाज्जायन्ते शृणुमांसप्रदोषजान् अधिमांसार्बुदङ्कीलङ्गलशालूकशुण्डिके पूतिमांसालजीगण्डगण्डमालोपजिह्विकाः विद्यान्मांसाश्रयान् मेधः संश्रयांस्तु प्रचक्ष्महे निन्दितानि प्रमेहाणां पूर्वरूपाणि यानि च अध्यस्थिदन्तौ दन्तास्थिभेदशूलं विवर्णता केशलोमनखश्मश्रुदोषाश्चास्थिप्रदोषजाः ऋक्पर्वणां भ्रमो मूर्च्छा दर्शनं तमसस्तथा अरुषां स्थूलमूलानां पर्वजानां च दर्शनं मज्जप्रदोषात् शुक्रस्य दोषात् क्लैब्यमहर्षणम् रोगी वा क्लीबमल्पायुर्विरूपं वा प्रजायते न चास्य जायते गर्भः पतति प्रस्रवत्यपि शुक्रं हि दुष्टं सापत्यं सदारं बाधते नरम् इन्द्रियाणि समाश्रित्य प्रकुप्यन्ति यदा मलाः उपघातोपतापाभ्यां योजयन्तीन्द्रियाणि ते स्नायौ सिराकण्डराभ्यो दुष्टाः क्लिश्नन्ति मानवं स्तम्भसङ्कोचखल्लीभिर्ग्रन्थिस्फुरणसुप्तिभिः मलानाश्रित्य कुपिता भेदशोषप्रदूषणं दोषा मलानां कुर्वन्ति सङ्गोत्सर्गावतीव च विविधादशितात् पीतादहिताल्लीढखादितात् भवन्त्येते मनुष्याणां विकारा य उदाहृताः तेषामिच्छन्ननुत्पत्तिं सेवेत मतिमान् सदा हितान्येवाशितादीनि न स्युस्तज्जास्तथामयाः रसजानां विकाराणां सर्वल्लङ्घनमौषधं विधिशोणितिके ध्याये रक्तजानां भिषग्जितं मांसजानां तु संशुद्धिः शस्त्रक्षाराग्निकर्म च अष्टौ निन्दितिके ध्याये मेदोजानाय चिकित्सितम् अस्त्याश्रयाणां व्याधीनां पञ्चकर्माणि भेषजं बस्तयः क्षीरसर्पिंषि तिक्तकोपहितानि च मज्जशुक्रसमुत्थानामौषधं स्वादुतिक्तकम् अन्नं व्यवाय व्यायामौ शुद्धिः काले च मात्रया शान्तिरिन्द्रियजानां तु त्रिमर्मीये प्रवक्ष्यते स्नायुवादिजानां प्रशमो वक्ष्यते वातरोगिके
न वेगान् धारणे ध्याये चिकित्सासङ्ग्रहः कृतः मलजानां विकाराणां सिद्धिश्चोक्ता क्वचित् क्वचित्। व्यायामादूष्मणस्तैक्ष्ण्याद्धितस्यानवचारणात् कोष्ठाच्छाखा यान्ति द्रुतत्वान्मारुतस्य च। तत्रस्थाश्च विलम्बन्ते कदाचिन्न समीरिताः नादेशकाले कुप्यन्ति भूयो हेतुप्रतीक्षिणः। वृद्ध्याविष्यन्दनात् पाकात् स्रोतोमुखविशोधनात् शाखा मुक्त्वा मलाः कोष्ठं यान्ति वायोश्च निग्रहात्। अजातानामनुत्पत्तौ जातानां विनिवृत्तये रोगाणां यो विधिर्दृष्टः सुखार्थी तं समाचरेत्। सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः ज्ञानाज्ञानविशेषात्तु मार्गामार्गप्रवृत्तयः। हितमेवानुरुध्यन्ते प्रपरीक्ष्य परीक्षकाः रजोमोहावृतात्मानः प्रियमेव तु लौकिकाः। श्रुतं बुद्धिस्मृतिर्दाक्ष्यं धृतिर्हितनिषेवणं वाग्विशुद्धिः शमोधैर्यमाश्रयन्ति परीक्षकम्। लौकिकं नाश्रयन्त्येते गुणा मोहरजश्रितं तन्मूला बहवो यन्ति रोगाः शारीरमानसाः। प्रज्ञापराधाध्यहितान् अर्थान् पञ्च निषेवते सन्धारयति वेगांश्च सेवते साहसानि च। तदात्वसुखसंज्ञेषु भावेष्वज्ञोऽनुरज्यते रज्यते न तु विज्ञाता विज्ञाने ह्यमलीकृते। न रागान्नाप्यविज्ञानादाहारानुपयोजयेत् परीक्ष्य हितमश्नीयाद् देहो ह्याहारसम्भवः। आहारस्य विधावष्टौ विशेषा हेतुसंज्ञकाः शुभाशुभसमुत्पत्तौ तान् परीक्ष्य प्रयोजयेत्। परिहार्याण्यपथ्यानि सदा परिहरन् नरः भवत्यनृणतां प्राप्तः साधूनामिह पण्डितः। यत्तु रोगसमुत्थानमशक्यमिह केनचित् परिहर्तुं न तत्प्राप्य शोचितव्यं मनीषिभिः। तत्र श्लोकाः आहारसम्भवं वस्तु रोगाश्चाहारसम्भवाः हिताहितविशेषाच्च विशेषः सुखदुःखयोः। सहत्वे चासहत्वे च दुःखानां देहसत्त्वयोः विशेषो रोगसङ्घाश्च धातुजा ये पृथक् पृथक्। तेषां चैव प्रशमनं कोष्ठाच्छाखा उपेत्य च दोषा यथा प्रकुप्यन्ति शाखाभ्यः कोष्ठमेत्य च। प्राज्ञाज्ञयोर्विशेषश्च स्वस्थातुरहितं च यत् विविधाशितपीतीये तत्सर्वं सम्प्रकाशितम्। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते सूत्रस्थाने विविधाशितपीतीयो नाम 28 अध्यायः। इति अन्नपानचतुष्कः।